అందరికీ నమస్కారం. నా పేరు శరదృతి. మా అమ్మగారి పేరు లక్ష్మీ ప్రసన్న. మా నాన్నగారి పేరు మనోహర్. మా గురువు గారి పేరు సుధావాణి గారు. నేనిప్పుడు 18వ అధ్యాయం చాప్టర్ టెస్ట్ ఇవ్వబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ అష్టాదశోऽధ్యాయः. మోక్షసన్యాసయోగः. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య च ऋषिकेश पृथक् केशिनिषूदन श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयनं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यनीति मे पार्थ निश्चयनं मतमुत्तमं नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहातस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागं नैवं त्यागफलं लभेत् कार्यमित्यैव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागी सात्विको मतः न द्वेष्टि कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः न हि देहभृताश्चक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी स त्यागी इत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्म न फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानां तथा कर्त कारणां च पृथक्विधां विविधश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमं शरीरवान् 14 మళ్ళీ చెప్పు. अधिष्ठानां तथा कर्त अधिष्ठानं तथा कर्त कारणं च पृथक्विधम् కారణం కాదు కరణం अधिष्ठानं तथा कर्त करणं च पृथक्विधं विविधश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमं शरीरवान् मनोभिर्यत् कर्म प्रारभते नरः नायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं शान्तिकर्तारम् आत्मानं केवलं तु यः पश्येत्य कृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावः बुद्धिरस्य न लिप्यते हत्वापि सैमान् लोकान् न हन्तिरनिबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना कारणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसाङ्ख्याने एतावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अपलाप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्षतपौरुषं मोहाधारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो न संवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलाप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्रकृताशब्दः शतो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते
बुद्धिर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानान् शेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति य मन्यते तामसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामातान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति धुर्मेधा धृतिः सा तामसी मता सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्ते च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात्तिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तपा कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः समोदामतपःशौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजोदृद्धाक्ष्यं युद्धे चाप्यपलायनं ध्यानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिगौरज्यवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यपि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतसिद्धिं यथा विन्दति तच्छृणु यत्तः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं सर्वकर्मणातमभ्यर्च्य స్వకర్మణ మనం ఒకసారి ఫస్ట్ నుంచి చెప్తా ఈ శ్లోకం చెప్పు యతః ప్రవృత్తిర్భూతానాం येन सर्वमिदं ततं स्वकर्मणातमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृतः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमं संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे तमथेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयांस् त्यक्त्वा रागद्वेषौ वियुज्य च विविक्तसेवी लघ्वासी यतवाक्कायमानसः ज्ञानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुञ्च निर्ममश्चान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोषति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावानष्टास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्मण्यपि सदा कुर्वन्नो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति सत्त्वं शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अटथे त्वमहङ्कारात् न शोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यै स व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय
निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृदेशेऽर्जुन तिष्ठति भ्रामयन् भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया न विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजी मां नमस्कुरु मामे वैशिष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न అది రికార్డ్ అవుతుంది. चातुर्यवेवाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अद्यैष्यैते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनैहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभालोकान् प्राप्नुयात् पुण्यकर्मणां कश्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कश्चिदज्ञानसम्मोहः प्राणशस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धः तत्त्वत्प्रसादान्मयाच्युतः स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रोषम् अधिभूतं रोमहर्षणं व्यासप्रसादान् అధిభూతం కాదు, అద్భుతం నాది. అద్భుతం రోమహర్షణం. अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् इमं गुह्यतमं परं योगं योगेश्वरात् कृत्स्नात् साक्षात् कथयत स्वयं राजन् संस्मृत्य संवादमिमम् अद्भुतं केशवार्जुन्योः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृत्स्नः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो बुद्धिः नीतिर्मतिर्मम ॐ तत्सदिति श्रीमन्महाभारते शतसाहस्रिकायां संहितायां वैयासिक्यां श्रीमद्भीष्मपर्वणे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। శరతృతి బాగా మెమరీ అయితే చాలా బాగుంది, కానీ చిన్న చిన్న మిస్టేక్స్ ఉన్నాయి నాన్న. కర్తవ్య అన్నావు, 6th శ్లోకం చెప్పు ఒకసారి. కర్తవ్య అని అది చెప్పు. కర్తవ్య నీతి మే పార్థ కదా, అది కర్తవ్య అన్నావు. అదొకటి. 9th లో త్యా 9th లో కూడా ఒక చిన్న వచ్చింది. 10th లో త్యాగి దగ్గర కూడా చిన్న మిస్టేక్ అన్నావు. అట్లా చిన్న చిన్నవి వచ్చినాయి. మళ్ళీ 28 శ్లోకం ఒకసారి చెప్పు. అయుక్త అది చెప్పు. అయుక్త 28 అయుక్త ప్రాకృతస్థః అది కూడా ఒక చిన్న కరెక్షన్ ఉంది. చిన్న చిన్న కరెక్షన్స్ ఉన్నాయి. అట్లా దీర్ఘాల దగ్గర అవి మెమరీ అయితే బాగుంది, కానీ అవి స్పీడ్లో వచ్చేస్తున్నాయి. అది కొంచెం కంట్రోల్ చేసుకోవాలి. ఓకేమా? అదర్వైజ్ అంతా బాగుంది. లైన్ అయితే బాగానే వచ్చింది, కానీ ఆ స్పీడ్లో మిస్టేక్స్ అయినాయి చిన్న చిన్నగా.